वेङ्कटञ्जलाव विदितं तं त्यागराजं विभुं कल्याणीं कमलाम्बिकाञ्जगलगे कारुण्यकादम्बिकीं कुरुहेकमलालयं श्रुतिमहत् तीर्थञ्च सात्ताभिदो सेवेदच्छुरवीकृधाकिलदिशं सौगन्धिखाद्यो वीरः महद्यो नमः स्वस्ति प्रजाभ्य परिपालयन्ताम् यागेन मार्गेण महीमगीषाः गोपूसरेभ्य शुभमस्त्रित्यं लोकाः समस्ताः सुखिनो भवन्तु तथास्तु। काले वर्षतु पर्जन्याः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो भूसुरा सन्तु निर्भयाः स्वस्ति मन्त्रार्था सत्या सबला संस्थिति भवन्तु महान्तो न गृह्णन्तु तथास्तु। श्रीमदासेति हिमाचल पर्यन्त भरतखण्डान्तर्गत चोळमहीमण्डल महामण्डल राजपालस्याः अनादिमलमलिन भवान् निमग्न मज्जनोन्मज्जन विवस पशुपाश विमोचन अनचिकृक्षापर वसपर शिवस्वेच्छा गृहीतार्चमूर्तिः पंचक्रोध क्षेत्र मध्ये परमोक्तपदय महत्तर मधर्षिगण महिम भगिनस्याः भूलोक कैलास श्रीनगर कमलापुर देवाश्रयपुर क्षेत्रवारपुर वल्मीघनाथपुर महापुर मूलाधारपुर अंतर्बाहेश्वरपुर स्कंदपुर गणजित्पुर मुजुकुंदपुर हाडगेश्वरपुर देवयागपुर चमत्कारपुर व्याघ्रपुर गयापुर इद अनेक नामा विख्यातस्याः सप्तगणस्थल मुख्यतया मगिनस्याः जनगमात्रेण सर्वस्यापि जन्तोः जडिमृति वैरैन मुक्तिप्रदतया सर्वपुराणैरपि संस्कृतस्याः विराट् पुरुष श्री हृदयस्थानमिति विश्वविख्यावर विख्यापितस्याः महालक्ष्म्याः हृदयस्थानतया महाभाग्य महाजना वासभूतस्याः संबंध सुंदरवागीशबोधादि मणिवाचकादि महाशभक्त चतुष्टक गाथागविध महिम भगिनस्याः अगस्त्यदूर्वासो मुखमुनिवर निकरैरतिचिरम् उचिततया पवित्रीकृतस्याः भ्रमरानङ्काम्बा समेत श्रीमद् अजलेश्वरस्य सन्निधौ आस्तिकवरेण नास्तिकवचोदूनेन नमिनन्ति नामः स्वभक्तवर्गेण भक्त्या समर्पितैः कमलालेजनपूरितैः चण्डभादेऽपि निर्वाणैः दीपगणैः प्रख्यापित स्वभक्त महत्तर माहात्म्यस्याः दण्डी नाम स्वभक्ताग्रे सरसमुद्रध देवतीर्थ कमलालयतीर्थाख्य महापुण्य तडाग विराजमानस्याः षोडशभिः शेषतीर्थैः चतुष्षष्ट्या तीर्थकट्टैश्च शोभमानस्याः द्वितीय काशीति नामाप्ततया अद्वितीयस्याः वृद्धाचलक्षेत्र मध्ये प्रवहन् मणिमुक्ताभिख्य महानदीपूर मज्जिदस्याः द्वादशसहस्र संख्याकस्याः स्वर्णतनोगस्याः कमलालेजनमध्याद् धृति प्राप्तस्याः सुन्दरमूर्तेः अखिलाश्चर्य करमहिम हेतुभूत पुण्यपुण्यप्रद निवासस्याः पुरागिलपुत्र प्रेक्षया अस्मिन्नेव क्षेत्रे चिरगत दुष्कर तपोविशेषेण परमपुरुषेण नारायणेन प्रसन्नात् वरदित् सया वल्मीकवत्यात् आविर्भूतात् सोमास्कन्दरूपिणः त्यागेशस्य कृपयाः विशेषः अस्य देवोत्तमस्य देवतासार्वभौमस्य अखिलाण्डकोटि ब्रह्माण्डनायकस्य सकलमूढ सृष्टिस्य संहार ध्रुवपावनकर पंचकृत्तिकास्य महोदः श्री नीलोत्पलाभ्यः कमलाभ्यः समे वल्मीकेशस्य त्यागेशस्य सुत्रमूर्ति कल्याण महोत्सव कैलास महोत्सव सर्वेषां महाजनानां भक्तजनानां सर्वाभीष्टहन्तम् सकल सौभाग्यहन्तम् धनगणक वस्तुवाहन लक्ष्मीकटाक्षहन्तम् आचन्द्रार्क वंशाभिवृद्धम्
ಆದಿತ್ಯಾನಾಂ ನವಾನಾಂ ಗ್ರಹಾನಾಂ ಆನುಕೂಲದಾಹೃತಂ ಪೂಜಾದಿನಿ ಭವಂತೋ ಮಹಾಂತೋಳಗಂಧಂತೋ ತದಾಸ್ತು ಸರ್ವೇ ಜನಾ ಸುಖಿನೋ ಭವಂತು ತದಾಸ್ತು ಸಹನ್ಮಂಗಲಾನಿ ಹಂತೋ